श्रीमद्भैरवशेखरे प्रविलसच्चन्द्रामृताप्लावितम् क्षेत्राधीश्वरयोगिनीसुरगणैः समाराधितम् आनन्दानवकम् महात्मकमिदम् साक्षात् गङ्गामृतम् वन्दे श्रीप्रथमम् कराम्बुजगतम् पात्रविशुद्धिप्रदम् श्यामे श्यामरते सवासनगते मुण्डाजमालावृते श्वसनमोककुचे करावृतकटि प्रान्त्रे विमुक्ताम्बरे खड्गे छिन्न शिरो बरा भय करे सावावर्तसे मुदा पात्रत्वं प्रथमं गृहान सुदया पूर्णं दयाधीयताम् ओम समुद्रमध्यमाने तु क्षीराब्दो सागरोत्तमे तत्रोत्पन्नां सुरां देवीं कन्यकारूपधारिणीं गोक्षीरसदृशाकारां फेनामृतसमुद्भवां अष्टादशभुजैर्युक्तां नीरजायातलोचनां आनन्दशेखरे जाता आनन्दश्च महेश्वरः तयोर्योगेत् भवेत् ब्रह्मा विष्णुश्च शिव एव च तस्मादिमां सुरां देवीं गुरुणोऽहं तञ्जोम्यम् इदं पवित्रं मृदायुः वैश्यं श्वासमुच्छेदं कारणं भैर्वोहितं चित्ते स्वातन्त्रभावात्वात् तस्यानन्दमयात्मनः तन्मयत्वाञ्च भावानां भावोच्छेन्द्रसकारिणे शिशुमुनान्तर्विकासाय सुरसङ्घेन पीयते तस्मादिमां सुराङ् देवीं पूर्णोऽहं तां जुहोम्यम् ॐ माज्ञा गुरुणां करुणा निधीनां माया चन्मयानाम् श्रीकुण्डले तोण्डचिदाग्निकुण्डे वाचां सुधां चैव समर्पयामि ॐ ब्रह्मार्पणं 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 ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिनाम् ॐ अहं तत्त्वाय शोधयामि स्वाहा कुलकुण्डलनी मुखे जुहोमि जुखस्स परमामृतम् जय गुरुदेव।